नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमोऽग्रे वधाय च दूरे वधाय च नमो हन्तरे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीत्याय च कूल्य नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमातार्याय च लाध्याय च नमः षष्प्याय च फेन्याय च नमः सिगत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपत्याय च नमः किंशलाय च क्षयजनाय च नमः कवर्धने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्थल्प्याय च गेह्याय च नमः काट्याय च कप्रेष्ठाय च नमो हृदयाय च रमेश्मः पाकं सव्याय च रजस्याय च नमः शुष्क्याय च हरत्याय च नमो लोप्याय च लोप्याय च नमोर्व्याय च शून्याय च नमः पर्ण्याय च पर्णसिद्ध्याय च नमोपगुरमाणाय